ॐ कल्याण्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ मायायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ सुन्दर्यै नमः ॐ सौभाग्यवत्यै नमः ॐ क्लीङ्कार्यै नमः ॐ सर्वमङ्गलायै नमः ॐ ह्रीङ्कार्यै नमः ॐ स्कन्दजनन्यै नमः ॐ परायै नमः ॐ पञ्चदशाक्ष्यै नमः ॐ त्रिलोक्यमोहनाधीसाय नमः ॐ सर्वासापूरवल्लभायै नमः ॐ सर्वसंक्षोभणाधीशायै नमः ॐ सर्वसौभाग्यवल्लभायै नमः ॐ सर्वार्थसाधकाधीशायै नमः ॐ सर्वरक्षाकाराधिपायै नमः ॐ सर्वरोगहराधीशाय नमः ॐ सर्वसिद्धिप्रदाधिपायै नमः ॐ सर्वानन्दमयाधीशायै नमः ॐ योगिनीचक्रनायिकायै नमः ॐ भक्तानुरक्तायै नमः ॐ रक्ताङ्ग्यै नमः ॐ शङ्करार्थशरीरिण्यै नमः ॐ पुष्पबाणेक्षुकोदण्डायै नमः ॐ पासाङ्कुशकरायै नमः ॐ उज्ज्वलाय नमः ॐ सच्चिदानन्दलह्यै नमः ॐ श्रीविद्यायै नमः ॐ परमेश्वर्यै नमः ॐ अनङ्गकुसुमोद्यानायै नमः ॐ चक्रेस्यै नमः ॐ भुवनेश्वर्यै नमः ॐ गुप्तायै नमः ॐ गुप्ततरायै नमः ॐ नित्यायै नमः ॐ नित्यक्लिन्नायै नमः ॐ मदद्रवायै नमः ॐ मोहिन्यै नमः ॐ परमानन्ददायै नमः ॐ कामेश्यै नमः ॐ तरुणीकलायै नमः ॐ कलावत्यै नमः ॐ भगवत्यै नमः ॐ पद्मरागकिरीटिकायै नमः ॐ रक्तवस्त्रायै नमः ॐ रक्तभूषायै नमः ॐ रक्तगन्धानुलेपनायै नमः ॐ सौगन्धिककलसद्वेण्यै नमः ॐ मन्त्रिण्यै नमः ॐ तन्त्ररूपिण्यै नमः ॐ तत्त्वमध्यै नमः ॐ सिद्धान्तपुरवासिन्यै नमः ॐ श्रीमत्यै नमः ॐ चिन्न ॐ चिन्नमयै नमः ॐ देव्यै नमः ॐ कौलिन्यै नमः ॐ परदेवतायै नमः ॐ कैवल्यरेखायै नमः ॐ वसिन्यै नमः ॐ सर्वैश्वर्यै नमः ॐ सर्वमातृकाय नमः ॐ विष्णुस्वस्थ्यय नमः ॐ वेदमध्यै नमः ॐ सर्वसन्तप्रदायिन्यै नमः ॐ किङ्करीभूतगीर्वाण्यै नमः ॐ सुधावापीविनोदिन्यै नमः ॐ मणिपूरसमासीनायै नमः ॐ मणिपुरसमासीनाय नमः ॐ अनाहताब्जनिवासिन्यै नमः ॐ विशुद्धचक्रनिलयायै नमः ॐ आज्ञापद्मनिवासिन्यै नमः ॐ कलामूर्त्यै नमः ॐ सुषुम्नाद्वारमध्यगायै नमः ॐ योगीश्वरमनोध्येयाय नमः ॐ परब्रह्मस्वरूपिण्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्रचूडायै नमः ॐ पुराणागमरूपिण्यै नमः ॐ ओम्... क ॐकार्यै नमः ॐ विमलायै नमः ॐ विद्याय नमः पञ्चब्रह्मरूपिण्यै नमः ॐ भूतेश्वर्यै नमः भूतमध्यै नमः ॐ पञ्चासत्पीठरूपिण्यै नमः ॐ षोडशान्यास महारूपायै नमः ॐ कामाक्ष्यै नमः ॐ दशमातृकायै नमः ॐ आधारशक्त्यै नमः ॐ अरुणायै नमः ॐ लक्ष्म्यै नमः ॐ त्रिपुरभैरव्यै नमः ॐ रहःपूजासमालोलाय नमः ॐ त्रिकोणमध्यनिलयाय नमः ॐ विन्दुमण्डलनिलयाय नमः ॐ वसुकोणपुरावासाय नमः ॐ दशार्ध्वयवासिन्यै नमः ॐ चतुर्दशार चक्रासाय चक्रस्थायै नमः ॐ चतुर्दशारचक्रस्थायै नमः ॐ वसुपद्मनिवासिन्यै नमः ॐ स्वराब्जपत्रनिवासिन्यै नमः ॐ वृत्तत्रयनिवासिन्यै नमः ॐ चतुरस्रस्वरूपास्याय नमः ॐ नवचक्रस्वरूपिण्यै नमः ॐ महानित्यायै नमः ॐ विजयायै नमः ॐ कात्यायन्यै नमो नमः